सर्वमङ्गलदायिनीं दिव्यमानवसंस्कृतिः वसतु मामकहृदयकमले लसतु भारतभूतले सर्वमङ्गलदायिनी पावनेऽस्मिन् भरतदेशे ऋषिवराणां जन्मदेहे पावनेऽस्मिन् भरतदेशे ऋषिवराणां जन्मदेहे तुङ्गहिमनगराजितेऽस्मिन् तुङ्गहिमनगराजितेऽस्मिन् संस्कृताश्रितसंस्कृतिः सर्वमङ्गलदायिनी पूर्वजानां गहनतपसा उल्लसंस्कृतभव्यकमलं पूर्वजानां गहनतपसा उल्लसंस्कृतभव्यकमलम् अनवरतमिदममृतमतुलम् अनवरतमिदममृतमतुलं पूरयति नवसौरभम् सर्वमङ्गलदायिनी वहतु पुनरियमार्यभुवने कविभिरनिशं सेविता वहतु पुनरियमार्यभुवने कविभिरनिशं सेविता मुनिविराजितमन्त्रनिनदै मुनिविराजितमन्त्रनिनदै संस्कृतासुरभारते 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 वेदिकायाम् उपविष्टवतां ज्येष्ठानां पुरतः तथा मम पुरतः उपविष्टवतां संस्कृतमातुः अत्यन्तप्रियपुत्राणां पुरतः सविनयं प्रणम्य संस्कृतविचारमथनकार्यक्रमे भवद्भिः सह कानिचन कार्याणि मथनं कर्तुम् अहमिच्छामि। अत्र लिखितमस्ति कार्यक्रमस्य नाम संस्कृतमन्थन इति। वयम् एक मथनविषये वयं श्रुतवन्तः क्षीरसागरमथनम् इति वयं पूर्वं श्रुतवन्तः। क्षीरसागरे देवाः असुराः च मिलित्वा मथनं कृतवन्तः। यदा मथनं कृतवन्तः तदानीम् अमृतम् उपरि आगतम्। यदा यदा मथनं करोति यदा यदा विचारं करोति विचारकारणेन अस्माकम् अन्तरङ्गे अपि अमृतसमानचिन्तनम् उपरि आगच्छति। अस्माकं सर्वेषाम् अन्तरङ्गे एकस्मिन् भागे असुराः एकस्मिन् भागे देवाः मिलित्वा मथनं कुर्वन्ति। दुर्विचाराः असमीचीनविचाराः अन्यपार्श्वे उत्तमविचाराः सद्विचाराः गुणयुक्तविचाराः एतयोः मध्ये यदा यदा मथनं चलति मथनकारणेन वयं जानीमः यदा केड् भवति यदा दधि भवति दधि मध्ये यदा मथनं करोति मथनेन किम् आगच्छति? किमपि न आगच्छति वा? नवनीतम् आगच्छति। यदा मथनं करोति तदा नवनीतम् आगच्छति। वयं श्रुतवन्तः अस्माकं सर्वेषाम् ईश्वरः भगवान् कृष्णः तस्य अन्य एक नाम अस्ति। कः नाम? नवनीतचोरः। पश्यतु भगवान् चोरः वा? भगवान् चौर्यकार्यं करोति वा?
तत्र वदति यस्य अन्तरङ्गे मथनकारणेन नवनीतम् इत्युक्ते शुद्धिः मृदुत्वं कर्म एतत् द्वयं यस्य अन्तरङ्गे भवति तस्य हृदयं तदेव नवनीतं तस्य हृदयं भगवान् आगत्य चोरयेत् मां स्वीकरोतु स्वीकरोतु इति प्रार्थना करणीया नास्ति निरन्तरम् अहोरात्रं 24 घण्टाः अपि प्रातरारभ्य सायंकालपर्यन्तम् अस्माकम् अन्तरङ्गे एतस्य समाजस्य निमित्तं मानवराशि निमित्तं उत्तमकार्यं करणीयम् इति यदा विचारमथनं चलति तद् मथनतः यद् नवनीतम् आगच्छति उत्तम कार्याणि अग्रे आगच्छन्ति भगवान् कृष्णः अथवा शिवः यः कोऽपि रूपे भवतु सः भगवान् स्वयमेव तदागत्य स्वीकरोति इति विचारमथनस्य अर्थः अस्माभिः सर्वैः किं कार्यं करणीयं तदर्थं मथनं करणीयं चेत् विचारैः मथनं करणीयं चेत् विचारेण चिन्तनेन मथनं करणीयं चेत् भारतीय चिन्तन परंपरा कीदृशी आसीत् इति अस्माभिः ज्ञातव्यम् भारतीय चिन्तन परंपरायाः अवगमनं विना वयं मथनं कर्तुं न शक्नुमः अद्य अस्माकं दुस्थितिः अस्माकं कष्टकालः इति वदामि एकमेव विचारमथनाय अस्माकं युवशक्तिः अग्रे एतावत् पर्यन्तं न आगतम् आंग्लेय भाषा प्रभाव कारणेन इंग्लिश भाषा प्रभाव कारणेन न तु इंग्लिश भाषा इंग्लिश संस्कृति प्रभाव कारणेन अस्माकं सर्वेषाम् अन्तरङ्गे यूरोपियन् रीत्या यत् चिन्तनमस्ति पाश्चात्य देशे यत् चिन्तनं चलति तेषाम् उपयोग अनन्तरं सर्वं ये यत् यत् त्यक्तवन्तः तेषां वस्त्रं भवतु तेषां भोजनं भवतु तेषां विद्याभ्यासः भवतु तेषां पुस्तकानि भवतु तेषां विचारः भवतु यत्किमपि पाश्चात्यदेशेन यत् यत् त्यक्तमस्ति तत् सर्वमपि फैशन् इति एकं नामं दत्त्वा वयं स्वीकृत्य वयम् आनन्देन नृत्यं कुर्मः मित्राणि अस्माभिः चिन्तनीयम् अस्माकम् एक परंपरा अस्ति एकस्मिन् समये अस्माकं भारतभूमिः अस्माकं भारतमाता लोकस्य उत्तुङ्गस्थाने गुरुस्थाने उपविश्य समग्र विश्वस्य कृते ज्ञानस्य प्रकाशं दत्तवन्तः वयं जानीमः कतिचन वेदवाक्यानि वयं श्रुतवन्तः कृण्वन्तो विश्वमार्यम् लोकाः समस्ताः सुखिनो भवन्तु ओम शांति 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 सर्वे भवन्तु सुखिनः यत्किमपि स्वीकरोतु प्रपञ्चस्य निमित्तं लोकस्य निमित्तं विश्वस्य निमित्तं एतादृश उदात्त चिन्तनम् अस्माकं राष्ट्रतः आगतं कया भाषया आगतम् एतत् सर्वं संस्कृतेन तत्रैव संस्कृतस्य वैशिष्ट्यम् मम हस्ते वेदग्रन्थाः सन्ति 4 वेदाः सन्ति ऋग्वेद यजुर्वेद सामवेद अथर्ववेद अथवा उपनिषदः सन्ति आगमाः सन्ति शास्त्राणि सन्ति सर्वविध नाटकानि काव्यानि भारतस्य ज्ञानभण्डारः मम गृहे अस्ति किन्तु अहं संस्कृतं न जानामि किं प्रयोजनम् एतानि सर्वाणि पुस्तकानि मस्तके स्थापयित्वा निद्रां कर्तुं शक्नुमः तदेव अधुना चलति खलु बहुषु गृहेषु रामायणं भवति महाभारतं भवति भगवद्गीता भवति सर्वं भवति किमर्थं वर्षे एकवारं यदा विजयदशमी आगच्छति तस्मिन् दिने धूळि सर्वं निर्मार्ज्य सर्वाणि पुस्तकानि एकत्र स्थापयित्वा वयं पूजां कुर्मः मम प्रिय मित्राणि ग्रन्थाः पुस्तकानि पूजां कर्तुं न पूजा करणीया ग्रन्थानां पूजा ज्ञान
पूजा अस्माभिः कथं करणीयं? पुष्पैः न, वाक्यैः, अस्माकं सम्भाषणद्वारा। वाग्देवी अस्ति सरस्वती, वाग्देव्याः पूजा वाक्यकुसुमैः करणीया, संस्कृतपदैः करणीया। यदा यदा वयं संस्कृतं वदामः, यदा यदा वयं संस्कृतेन सम्भाषणं कुर्मः, कण्ठपाठं बैहार्ट् पठित्वा न, यदा विद्यालये स्कूल् मध्ये परीक्षानिमित्तं पठति तादृशं न, अस्माकम् अन्तरङ्गतः, अस्माकं हृदयतः एकं वाक्यम्, एकं संस्कृतवाक्यं स्वयमेव स्वाभाविकरूपेण यदा आगच्छति तद् केवलम् एकवाक्यं न। सहस्रवर्षाणां भारतस्य ऋषिपरम्परायाः, सहस्रवर्षाणां वेदपरम्परायाः, इतिहासपरम्परायाः, पुराणपरम्परायाः ध्वनिः अस्ति तत् संस्कृतम्। यदा अद्य अस्माकं सर्वेषाम् अन्ते, सर्वेषां भारतीयानाम् अन्ते सः यः कोऽपि भवतु संस्कृतम् अस्ति, संस्कृतम् अस्माकं कृते नूतनं न, किन्तु इदानीं न दृश्यते। कारणं किम्? अहम् एकं सामान्यम् उदाहरणं वदामि, एकं सरलम् उदाहरणं वदामि। अस्माकं गृहे पाकशाला किचन् मध्ये पाकशालायां पूर्वकाले, इदानीं ग्यास् एव अस्ति, पूर्वकाले काष्ठाः स्थापयन्ति वृक्षस्य, तत्र अग्निः भवति। बहु समयपर्यन्तं तस्य उपयोगं न करोति चेत् अग्नेः उपरि भस्म आगच्छति, एश्, अग्नेः उपरि भस्म अथवा क्षारम् आगच्छति। यदा अग्नेः उपरि भस्म आगच्छति तदा अग्नेः प्रकाशः बहिः न आगच्छति। सत्यं वा न वा? यदा वयं गृहे जानीमः माता आगच्छति, माता किं करोति? अग्निः आवश्यकं, सा किं करोति? एकं लघु कार्यं करोति, एकं लघु फू इति करोति। एकं लघु भूत्कारेण अग्नेः उपरि विद्यमान भस्म यदा निर्गच्छति तस्मिन् समये तत्र विद्यमान प्रकाशः स्वयमेव बहिः आगच्छति। समानमेव अस्माकं सर्वेषाम् अन्तरङ्गे संस्कृतम् इति अग्निः अस्ति एव, किन्तु सहस्रवर्षाणां पीडनकारणेन वयं जानीमः भारतस्य चरित्रम्। 800 वर्षाणि मुगलशासनं, 200 वर्षाणि आङ्ग्लेयशासनं। लोके कापि संस्कृतिः एतावत् दूरपर्यन्तं सहस्रं वर्षाणि अन्येषाम् अधीने जीवनं न कृतवन्तः। ये कृतवन्तः ते सर्वे तेषां जीवनमपि समापितवन्तः। किन्तु भारतीय संस्कृतिः, अस्माकं ऋषिपरम्परा, तेषां तपः कारणेन, तेषां समर्पणकारणेन, तेषां त्यागकारणेन अस्माकं परम्परा सहस्रवर्षाणाम् अनन्तरमपि एकं लघु भू इति करोति चेत् पर्याप्तं बहिरागच्छति। संस्कृतभारती तदेव कार्यं करोति। बहु बृहत् कार्यं किमपि नास्ति। वयं अस्माकं राष्ट्रे विदेशे यत्र यत्र भारतीयाः सन्ति तत्र सर्वत्र गत्वा वयं कानिचन संस्कृतपदानि पाठयामः। भवतः नाम किं, भवत्याः नाम किं, तत् एतत् अस्ति नास्ति, एतादृश लघु लघु पदानि उक्त्वा, लघु लघु वाक्यानि उक्त्वा तेषाम् अन्तरङ्गे विद्यमानं संस्कृतं वयं बहिरानयामः। अस्माकम् अनुभवः केवलं 10 दिनाभ्यन्तरे, विदिन् 10 days, यः कोऽपि भारतीयः भारते जन्म प्राप्तवान् चेत्, भारतीय भाषया सह तस्य सम्बन्धः अस्ति चेत् तस्य मुखतः संस्कृतं हिमालयतः गङ्गा इव निर्गलति। तादृशं सरलमस्ति संस्कृतं। संस्कृतपठनं किञ्चित्
शान्तिसूत्रे अस्ति एकं सूत्रं भवान् भगवन्तं द्रष्टुम् इच्छति चेत् एकपदं भवान् अग्रे स्थापयतु यदा भवान् एकपदम् अग्रे स्थापयति भगवान् 10 पदानि भवतः समीपम् आगच्छति किन्तु यावत् कालपर्यन्तं भवान् एकमपि पदं न स्थापयति भगवान् अपि चलनं न करोति प्रयत्नः अस्मत्तः भवेत् वयं किञ्चित् प्रयत्नं यदा कुर्मः तस्य फलं बहु शीघ्रम् आगच्छति पश्यतु अद्य दुबै मध्ये कौन्सिलेट् मध्ये अस्माकं संस्कृतकार्यक्रमः चलति 300 अत्र आगत्य एतत् भाषणं संस्कृतेन सम्पूर्णकार्यक्रमः गीतं संस्कृतेन नृत्यं संस्कृतेन स्वागतं संस्कृतेन भाषणं संस्कृतेन संस्कृतमयं वातावरणं वयम् अत्र दुबै क्षेत्रे द्रष्टुं शक्नुमः चेत् लोके कुत्र गन्तुं न शक्नुमः मम अनुभवः अस्ति अमेरिका राज्ये यत्र कुत्रापि वयं गच्छामः 42 राज्येषु अस्माकं कार्यं संस्कृतभारत्याः कार्यम् अत्युत्तमरीत्या चलति जनाः बहवः संस्कृतं पठितुम् आगच्छन्ति वयं किञ्चिदेव तेषां समीपं गच्छामः ते बहु आदरेण बहु स्नेहेन अस्माकं समीपम् आगच्छन्ति तस्मात् अस्माकम् एकं कर्तव्यमस्ति ईश्वरीयं कार्यमस्ति संस्कृतकार्यं भगवद्गीतायां भगवान् एक प्रतिज्ञां करोति यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदा आत्मानं सृजामि अहम् तदात्मानं सृजाम्यहम् यदा यदा धर्मस्य ग्लानिः भवति यदा यदा अधर्मस्य उपरि आगमनं भवति तदा भगवान् वदति मम आत्मा इत्युक्ते भगवान् इति यदस्ति तद् अहं सृजामि इति एकं क्रियापदम् भगवान् तत् कार्यं कुर्वन् अस्ति कुत्र सृजति अस्माकं सर्वेषाम् अन्तरङ्गे अस्माकं सर्वेषां मनस्सु कति कति कार्यकर्तारः आगच्छन्ति यदा यदा धर्मस्य ग्लानिः भवति भगवान् अस्माकं मस्तके उपविश्य अस्माकं हृदये उपविश्य सः चोदयति सः प्रचोदयति कार्यं करोतु संस्कृताय कार्यं करोतु आर्षसंस्कृतिनिमित्तम् एतादृश जडभावः त्यक्तव्यः किमर्थम् एवं निद्राम् आचरति निद्रातः उत्तिष्ठतु स्वामी विवेकानन्दः 150 वर्षपूर्वम् अमेरिकायां चिकागो आगत्य सः उक्तवान् रोदनस्य कालः समाप्तः रोदनं करोति चेत् कोऽपि न शृणोति दुर्बलः भवति चेत् किमपि प्रयोजनं नास्ति संस्कृते एकं सुभाषितमस्ति अजः अस्ति किल अजः इत्युक्ते गोड् अजः ईश्वरस्य समीपं गत्वा प्रार्थनां करोति हे भगवन् सर्वे मां घातन्ति व्याघ्रः अपि घातति सिंहः अपि घातति मनुष्यः अपि घातति सर्वे मम उपद्रवं कुर्वन्ति तत्र स्थित्वा सः रोदनं करोति अन्ते भगवान् वदति भवान् मम पुरतः शीघ्रं गच्छतु नो चेत् अहमपि भवन्तं मारयामि किल सुभाषितमस्ति एवम् अश्वं नैव गजं नैव व्याघ्रं नैव च अजापुत्रं बलिं दद्या देवो दुर्बलघातकः देवः अपि न इच्छति तादृश दौर्बल्यम् परस्परं भावयन्त श्रेयः परमवाप्नुयाम् इति वदति देवाः मनुष्याः परस्पर सहायेन एतत् विश्वं समग्रं विश्वम् उत्तमरीत्या चालयन्तु इति भगवान् अनुग्रहं कृतवान् यदा यदा मनुष्यः धर्मपालनं करोति तदा तदा देवः वृष्टिः ददाति अथवा अस्माकं यद्यत् आवश्यकं देवाः यच्छन्ति यदा यदा अधर्मः उपरि उपरि आगच्छति तदा
लोके एतादृश कष्टस्थितिः भवति। एतत् सर्वं केन कारणेन अद्य प्रवृत्तमस्ति? पश्यतु, ये एतस्याः संस्कृतेः मूलकार्यकर्तारः सन्ति, वयं भारतीयाः एतस्याः संस्कृतेः प्रभुः, संस्कृतभाषायाः प्रभुः मम अस्ति संस्कृतम्, अस्माकमस्ति संस्कृतम्, किन्तु वयं पठामः वा? न। कोऽपि यूरोपियन् संस्कृतं पठति चेत् अभिमानेन वयं गत्वा भाषणं कुर्मः, ओ सः संस्कृतं पठति, सः संस्कृतं पठति चेत् किं भवान् पठति वा? भवतः पुत्रः पठति वा? भवतः पुत्री पठति वा? संस्कृतविषये पृच्छति चेत् वदति मम पितामहः संस्कृतपण्डितः आसीत् इत्युक्ते पास्ट टेन्स् मध्ये एव संस्कृतम्। भविष्यत्काले अपि नास्ति, वर्तमाने अपि नास्ति। भूतकाले विद्यमान संस्कृतं भगीरथप्रयत्नेन अस्माकं कार्यकर्तारः वयं सर्वे मिलित्वा यदा गङ्गानदीं स्वर्गतः अथवा शिवस्य जटातः भगीरथः अनवरतप्रयत्नेन भूमिमानीय भूमौ कृषिनिमित्तं सः दत्तवान्, तादृशरीत्या वयं सर्वे मिलित्वा संस्कृतभाषा तस्य जटिलव्याकरणतः अथवा क्लिष्टम् इति जनानां मनसि एकः भावः अस्ति, ततः अधः आनीय सामान्यजनानां मुखे संस्कृतं नरीनृत्यतु इति वयं प्रार्थनां कुर्मः, तदर्थं वयं प्रयत्नं कुर्मः। संस्कृतभारत्याः कार्यं तदेव। वयं केऽपि संस्कृतपण्डिताः न, वयं संस्कृतविषये अधिकं किमपि न जानीमः। यदा मम परिचयविषये पण्डितः इति उक्तवान्, पण्डित इति पदस्य अर्थमपि अहं न जानामि। वयं सर्वे सामान्यमेव संस्कृतं जानीमः, किन्तु चिन्तयतु, सामान्य संस्कृतं जानाति चेत् लोके जनाः अस्माकम् एतादृश पूजां कुर्वन्ति। कः उक्तवान् संस्कृतस्य मूल्यं नास्ति इति? यत्र कुत्रापि वयं गच्छामः, संस्कृतेन सम्भाषणं कुर्मः, अस्माकं कृते एकः आसन्दः भवति। अस्माकं मूल्यं न तत्, संस्कृतस्य मूल्यं, भाषायाः मूल्यं, अस्माकं वेदानां मूल्यं, अस्माकं ज्ञानपरम्परायाः मूल्यं, अस्माकं ऋषीणां तपः तस्य मूल्यं। तस्मात् मम एका अपेक्षा अस्ति, अस्माभिः सर्वैः एकं व्रतं स्वीकरणीयम्। अहं स्वयं संस्कृतं वदामि। मम जीवने, अस्मिन् जीवने एव अहं संस्कृतेन सम्भाषणं करोमि। मम अन्तरङ्गतः संस्कृतं बहिरागच्छेत्। सर्वेषाम् अन्तरङ्गे संस्कृतमस्ति। यदा यदा वयं संस्कृतेन सम्भाषणं कुर्मः, यदा यदा वयं संस्कृतवैखर्या वदामः, अस्माकं मन्त्रशास्त्रे वदति भवान् शब्दब्रह्मणः सायुज्यं प्राप्नोति। तादृश एकवैशिष्ट्यमपि अस्ति संस्कृतस्य। शब्दस्य चत्वारः भागाः सन्ति। प्रथमभागः अस्ति पर, द्वितीयभागः अस्ति पश्यन्ति, तृतीयभागः अस्ति मध्यम, चतुर्थभागः एव वैखरी। चतुर्थभागं किम्? इतः आरभ्य कण्ठतः आरभ्य मुखपर्यन्तं वयं सर्वे यत् सम्भाषणं कुर्मः, एतत् सर्वं वैखरी अस्ति। किन्तु वैखरी शब्दे एकमन्त्र उपासनां करोति इति चिन्तयतु। एकमन्त्र उपदेशं स्वीकृत्य सः निरन्तरम् अक्षरलक्षं मन्त्रजपं यदा करोति, तस्य वैखरी ओं नमः शिवाय इति अस्ति इति चिन्तयतु, अथवा ओं नमो नारायणाय इति चिन्तयतु, कमपि मन्त्रं भवतु, तदेकलक्षवारम् अथवा 5,00,000वारं यदा वदति, पुनः मुखं न चलति, किन्तु मन्त्रः चलति खलु। मन्त्रं कुत्र चलति? अन्तरङ्गे चलति। तस्य नाम अस्ति मध्यम। मध्यमायां भवान् बहुकालम् उपासनां करोति, तत्
पश्यति इत्युक्ते संस्कृते कः अर्थः वयं द्रष्टुं शक्नुमः मन्त्रमूर्तिं वयं द्रष्टुं शक्नुमः कृष्णस्य एषः रूपः कृष्णस्य रूपमेवमस्ति देव्याः रूपमेवमस्ति शिवस्य रूपमेवमस्ति इति ऋषि तस्य अनुभवे सः दृष्टवान् वयमपि द्रष्टुं शक्नुमः कथं सम्भाषणेन संस्कृतकथनेन अहोरात्र संस्कृत उपासनया वयं पश्यन्ति पर्यन्तं गन्तुं शक्नुमः यदा पश्यन्ति मध्ये वयं स्थिरम् उपासनां कुर्मः तत्र निश्चल निर्विकार निराकार ब्रह्मणः पर इति शब्दं ब्रह्म इति वदति तस्य सायुज्यं वयं प्राप्नुमः एवं सामान्यमेकं मनुष्यं वाल्मीकि इति एकं व्याघ्रं राम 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 इति मन्त्रः महर्षिपर्यन्तं नीतवान् केवलं राम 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 इत्येव सः उक्तवान् किन्तु निरन्तरं शब्दोपासना कारणेन निरन्तर उपासनया तस्य अन्तरङ्गे शब्दस्य सर्वविध साध्यताः बहिरागताः वयं जानीमः खलु शब्दस्य कियत् प्राधान्यमस्ति इति इदानीम् आधुनिकशास्त्रं वदति एतस्य प्रपञ्चस्य सृष्टिः कथम् अभवत् सूर्यमण्डले प्रथम एकः स्फोटः जातः स्फोटः यदा अभवत् स्फोटे एकः शब्दः आगतः सः शब्दः एव ओम प्रणवशब्दः यदा ब्रह्माण्डे चलति तदेव अस्माकं शरीरे पिण्डाण्डे अपि चलति सम्पूर्ण ब्रह्माण्डस्य एक लघुरूपमस्ति अस्माकं शरीरम् उपासनया साधनया तपसा वयम् अस्माकम् अन्तरङ्गे तादृश ईश्वर साक्षात्कारं कुर्मः चेत् समग्र प्रपञ्चे वयं शान्तिम् आनेतुं शक्नुमः अद्य प्रपञ्चे शान्तिः कुतः भवति इति अन्विष्य सर्वे अटन्ति कुत्रापि शान्तिः नास्ति कुत्रापि समाधानं नास्ति कुत्रापि प्रेम नास्ति कुत्रापि अनुरागः नास्ति कुत्रापि परस्पर स्नेहः नास्ति सर्वत्र षड् रिवाः एव नृत्यं कुर्वन्ति काम क्रोध लोभ मोह मद मात्सर्यादि षड् रिवः यत्र कुत्रापि पश्यतु अमेरिकायाम् अहं प्रतिदिनं पश्यामि काम इति दुर्विकारस्य नटन नृत्यं चलति तत्र यत्र कुत्रापि गच्छतु यत्किमपि पठतु किन्तु तेषां कस्यापि स्वस्य उपरि नियन्त्रणं नास्ति समग्र विश्वस्य नियन्त्रणं कर्तुं ते इच्छन्ति कथं भयम् उत्पाद्य किन्तु स्वस्य शरीरस्य नियन्त्रणं नास्ति एकैकः तत्र किं किं करोति इति वयं वार्तापत्रिकायां पठामः अहं विवरणं कर्तुं न इच्छामि भवन्तः चिन्तयन्तु ते एजुकेटेड् जनाः पठितवन्तः विद्याभ्यासे अत्युन्नतशृङ्गे तिष्ठन्ति ते आधुनिक सर्वविध उपकरणानि सन्ति तत्र गत्वा गत्वा किम् अभवत् एक पिञ्चस्य एक स्विच् नोदनं करोति चेत् समग्र विश्वं भस्मीभूतं भवति किमर्थम् एतत् पठनम् एतस्य पठनस्य उपयोगः कः तस्मादेव अस्माकं ऋषयः उक्तवन्तः द्वे विद्ये वेदितव्ये विद्याद्वयम् आवश्यकं परा च अपरा परा विद्या अपरा विद्या इह लोके अस्मिन् लोके भूलोके वासः करणीयः चेत् एकस्याः विद्यायाः आवश्यकता अस्ति किन्तु सा विद्या किमर्थम् अन्येषां कृते समाधानं दातुम् अन्येषां साहाय्यं कर्तुम् अन्यैः सह प्रेम्णा वासं कर्तुम् अन्येषां सेवां कर्तुम् समग्र समर्पणाय अस्ति सा विद्या किन्तु अद्य यः
अधिकम् अधिकम् अधिकं पठति तस्य अधिक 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 अहङ्कारः भवति। यदा बालकान् पश्यतु 10th क्लास् तः अथवा +2 तः महाविद्यालयं कालेज् प्रति पादं स्थापयति तस्य अहङ्कारः मूर्ध्नि आगच्छति। सः चिन्तयति समग्रं विश्वं मम मस्तके एव चलति। सः पितुः अपि उपदेशं करोति, मातुः अपि उपदेशं करोति, पितामह्याः अपि उपदेशं करोति, समग्र विश्वस्य कृते उपदेशं करोति। एवम् उपदेशं कृत्वा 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 भारते केवलम् उपदेशी जनाः सन्ति, कार्यं न कुर्वन्ति केपि। कस्यापि कार्यं करणीयमिति इच्छा नास्ति। चिन्तयन्तु भवन्तः, वयं सर्वे भोजनं कुर्मः प्रतिदिनं। कृषकः, सामान्यः कृषकः, फार्मर् क्षेत्रे फील्ड् मध्ये तस्य रक्तं श्वेतं कृत्वा कार्यं न करोति चेत् इंजीनियर् भवतु, डॉक्टर भवतु, IAS भवतु, यत्किमपि भवतु, कथं भोजनं करोति? कृषिशास्त्रे बॉटनी मध्ये MSc PhD अस्ति, किन्तु एक लघु सस्यं वर्धयितुं सः शक्नोति वा? किं प्रयोजनम् एतादृशकार्यैः? सः एकस्य सस्यस्य निर्माणं करोति, तेन सस्येन प्रपञ्चस्य नाशः भवति। किल जेनेटिक् कुर्वन्ति किल इदानीं? समग्र प्रपञ्चस्य नाशः भवति तेन। किं किं विचित्रं कुर्वन्ति? कारणं किं? मनसि शुद्धिः नास्ति, अन्तरङ्गं निर्मलं नास्ति। अहम् एक रक्तवर्णस्य रेड् अथवा पीतवर्णस्य येल्लो ग्लास् स्थापयित्वा अहं पश्यामि इति चिन्तयतु। सर्वे येल्लो इति अहं पश्यामि, सर्वे पीतवर्णाः इति पश्यामि। अहं किं चिन्तयामि? ओ, सर्वेषां पीतरोगः अस्ति इति चिन्तयामि। जाण्डीस् इति वदति खलु, किन्तु जाण्डीस् न, मम उपनेत्रस्य एव प्राब्लम् अस्ति। मम स्पेक्स् एव तद् कार्यं करोति। मया मम परिष्कारः करणीयः। विश्वं सर्वं सम्यक् कर्तुं मया किमपि करणीयं नास्ति। अस्माकम् उपनिषदि वदति, हे मनुष्य, प्रथमम् उपविशतु। भवान् कुत्र धावनं करोति? कति वर्षेभ्यः भवान् धावन् अस्ति? किं प्राप्तवान्? भवतः धावनस्य प्रयोजनं किम्? भवतः कारणेन, भवतः जीवनेन एतस्य प्रपञ्चस्य कः गुणः? किमर्थं प्रपञ्चस्य, भवतः गृहस्य कः गुणः इति चिन्तयतु। अस्माभिः चिन्तनीयं खलु, मम जीवनं किमर्थम्? वयं स्वयं वदामः, ईश्वरस्य सृष्टिमध्ये अत्युत्तम सृष्टिः अस्ति मनुष्यः इति स्वयमेव वदति, अन्ये केपि न वदन्ति। किन्तु सः मनुष्यः एव एतस्य प्रपञ्चस्य नाशं करोति। तत्रापि के? ये अस्मत् सदृश एजुकेटेड् जनाः। कदापि वयं न चिन्तयामः प्लास्टिक् उपयोगः न करणीयः, वयं भाषणं कुर्मः। अथवा एकैककार्यं पश्यतां, स्थिरम् अमेरिकायां पश्यामि, ते वदन्ति भारते अथवा चैना मध्ये ते अधिक पेट्रोल् उपयोगं कुर्वन्ति, तस्मादेव अत्र ग्लोबल् वार्मिङ्ग् अभवत्। अमेरिकायां प्रति बालकस्य बालिकायाः जन्मदिने कियत् वेस्ट् कुर्वन्ति ते? एक प्रतिगृहे 4 कार्यालयानि सन्ति। कथं ते चिन्तयन्ति? अस्माभिः एकवारं चिन्तनं करणीयं, विश्वस्य कृते, एतस्य प्रपञ्चस्य कृते लोकं सम्पूर्णं मङ्गलमयं भवतु इति ये चिन्तितवन्तः, तेषां परम्परायां वयं जन्म प्राप्तवन्तः। तेषां मुखमासीत् वेदस्य कामपि प्रार्थनां स्वीकृत्य पश्यतु। उपनिषदि विद्यमान यत्किमपि मन्त्रं स्वीकरोतु, मम सुखं भवतु, मम पत्न्याः सुखं भवतु, मम गृहस्य सुखं भवतु, मम धर्मस्य, मम राष्ट्रस्य एव सुखं भवतु इति तत्र नास्ति।
लोका समस्ता सुखिनो भवन्तु, संपूर्ण लोके सुखं भवतु, भद्रं कर्णेभिः शृणुयाम देवाः। देवानां समीपे प्रार्थना करोति वेदमन्त्रः, मम कर्णद्वारा मम कर्णाभ्यां मया भद्रम् उत्तमम् एव श्रोतव्यम्। इत्युक्ते कः अर्थः? सर्वत्र उत्तमं भवति चेदेव मम कर्णे उत्तमवार्ता आगच्छति। मां परितः मम सराउण्डिङ्ग् सर्वत्र उत्तमानि कार्याणि भवन्तु इति प्रार्थयन्ति। मम चक्षुर्द्वयम् उपयुज्य मम नेत्रद्वयम् उपयुज्य मङ्गलानि कार्याणि द्रष्टव्यानि भगवन् इति प्रार्थनां करोतु। तस्य अर्थः लोके सर्वत्र मङ्गलं भवतु। यत्र यत्र अहं गच्छामि, यत्र यत्र भारतीयः अहं पादं स्थापयामि, तत्र सर्वत्र भारतस्य संस्कृतिः विश्वस्य कृते शान्तिः ददाति, सा संस्कृतिः भवतु इति भारतस्य प्रार्थना। अद्य तां प्रार्थनां वयं विस्मृतवन्तः। कारणं किम्? किं कारणं स्यात्? सा प्रार्थना संस्कृते नास्ति, सा प्रार्थना वेदे अस्ति, सा प्रार्थना उपनिषदि अस्ति, सा प्रार्थना पुराणेषु सन्ति, सा प्रार्थना भारतस्य काव्येषु सन्ति, सा प्रार्थना भारतस्य नाटकेषु सन्ति। भारतस्य समग्र साहित्य विकासे एषा प्रार्थना आसीत्। कालिदासः मेघसन्देशद्वारा अथवा कुमारसम्भवद्वारा यत्किमपि काव्यं भवतु, काव्यद्वारा लोकस्य कृते एतामेव सन्देशं दत्तवान्। किन्तु चिन्तयन्तु, अद्य एक नोवेल्, एक कादम्बरी कं सन्देशं ददाति? प्रपञ्चस्य कृते कं सन्देशं ददाति? स्वयं मनुष्यं स्वार्थं करोति। पुनः पुनः जीवने प्रातरारभ्य सायंकालपर्यन्तम् अहोरात्रं 24 घण्टाः अपि मे मे इति प्रार्थना। कः एवं प्रार्थनां करोति? अजः। किन्तु अस्माकम् अन्तरङ्गे एतस्य विश्वस्य कृते अहं कार्यं करोमि इति एका भावना यदा आगच्छति, तदा अस्माकम् अन्तरङ्गे विद्यमान ईश्वरीय चैतन्यम्, अस्माकम् अन्तरङ्गे विद्यमान जीवः, अस्माकं प्राणः, तस्य सम्पूर्ण लोके तस्य व्याप्तिः भवति। तस्मादेव खलु तस्य नाम विष्णुः। व्याप्नोति इति विष्णुः संस्कृते। संस्कृतं न जानाति चेत् कथम् अवगच्छामः? प्रातःकाले उपविश्य वयं विष्णुसहस्रनाम वदामः। मम कृते धनं प्राप्तव्यम् इति प्रार्थनां कृत्वा विश्वं विष्णुवषट्कारो इति वदामः। कः अर्थः? संपूर्ण विश्वे मम शरीरं व्याप्तिं प्राप्नोतु। एतस्मिन् संपूर्ण प्रपञ्चे मम प्राणः व्याप्तिं प्राप्नोतु। अहम् एतत् मात्रं न, समग्र विश्वस्य कृते मम जीवनेन उपयोगः भवतु। एकमात्र प्रार्थना संस्कृतस्य प्रार्थना। तां प्रार्थनां वयं विस्मृतवन्तः। कारणं संस्कृतं वयं त्यक्तवन्तः। वयं धनस्य पृष्ठतः धावनं कृतवन्तः, वयं स्थानस्य पृष्ठतः धावनं कृतवन्तः, अस्माकं सर्वमपि वयं त्यक्तवन्तः। अस्माकं वेषः, अस्माकं भूषा, अस्माकं भाषा, अस्माकं भोजनम्। अमेरिकायाम् अहं प्रतिदिनं पश्यामि, अस्माकं बालकाः केऽपि भारतीयभोजनं न इच्छन्ति। सर्वेषां कृते पिज़्ज़ा आवश्यकम्। कथमस्ति संस्कारः? पूर्वकाले भारते एकः सङ्कल्पः आसीत्, भोजने एकवारं स्पर्शं कृत्वा अनन्तरं मुखे स्पर्शं करोति चेत् तत् उच्छिष्टमस्ति। एवमेकं चिन्तनमासीत् खलु? अद्य अहं दृष्टवान्, छात्राः न्यूडिल्स् इति एकं वस्तु खादन्ति। अर्धं न्यूडिल्स् पात्रे, अर्धं न्यूडिल्स् मुखे, अर्धं न्यूडिल्स् मार्गे। का शुद्धि? समग्र शुद्धि विषये भाषणं करोति प्रातरारभ्य सायंकालपर्यन्तं। स्वयं
किं वस्त्रं धरति चिन्तयतु, स्वयं किं खादति चिन्तयतु। समग्र प्रपञ्चे विद्यमान सर्वाणि वस्तूनि भगवान् अस्माकं कृते निर्माय दत्त्वा भवन्तः सुखेन जीवनं कुर्वन्तु इति अस्माकं भगवान् न उक्तवान्। प्रपञ्चे विद्यमान अणुतः आरभ्य अत्यन्तं बृहत् गजपर्यन्तं सर्वेषाम् अस्मिन् लोके सर्वचराचराणामपि अस्मिन् लोके जीवनं कर्तुम् अधिकारः अस्ति, केवलं मनुष्यस्य न। सर्वेषां समान अधिकारः अस्ति। तस्मात् अस्माकं कृते किम् आवश्यकं, यावत् न्यूनम् आवश्यकं तावत् स्वीकरोतु। यस्य आवश्यकतायाम् अतिरिच्य अधिकं स्वीकृत्य स्थापयति सः चोरः इति अस्माकं शास्त्रे लिखति। अस्माभिः चिन्तनीयं, वयं सर्वे के वयम् एकत्र पश्यतु, अमेरिका सदृश धनिकराष्ट्राः बहवः राष्ट्राः सन्ति। ते धनं सर्वं सम्पाद्य 10 जनरेशन् कृते धनं सम्पाद्य एककोणे स्थापयन्ति इति कारणेन सोमालिया मध्ये जनाः भोजनं विना मरणं प्राप्नुवन्ति। भूमिमध्ये कियत् आवश्यकं तत्सर्वम् ईश्वरेण दत्तं। भगवान् सर्वमपि दत्तवान्, कल्पनं करोतु। किन्तु मनुष्यस्य स्वार्थता, मनुष्यस्य अहङ्कारः सर्वमपि स्वीकृत्य वयम् एकत्र स्थापयामः। वयमपि चिन्तयामः, भारते कति जनाः गृहं विना अटन्ति, किन्तु अस्मासु कति जनाः बृहत् गृहमपि न, महाभवनं, राजकीय भवनं भारते स्थापयित्वा अत्र आगत्य वासं कुर्वन्ति। तद् गृहं किमर्थम्? तस्य गृहस्य पुरतः ये दरिद्राः गच्छन्ति ते तद् गृहं दृष्ट्वा शापं कुर्वन्ति। एवं शापद्वारा पापसङ्ग्रहणं वयं स्वयं कुर्मः। तदेव भगवान् उक्तवान्, यत् आवश्यकं तत् उपयोगं करोतु, नो चेत् अन्यः कष्टम् अनुभवति। अहं किमर्थम् एतत् सर्वं वदामि? संस्कृतं किमर्थम् इति जनाः पृच्छन्ति, वै संस्कृत इति। अद्य पश्यतु, संस्कृतं नास्ति इति कारणेन जनानां मुखतः संस्कृतं गतं, जनानां विचारतः संस्कृतिः गता। संस्कृतं विना संस्कृतिः स्थातुं न शक्नोति। संस्कृतं दुग्धमस्ति चेत्, संस्कृतिः दुग्धमस्ति चेत् संस्कृतं तस्य पात्रम्। कल्चर् इति यद् वदति, संस्कृतिः इति यद् वदति, तस्य आधारः, तस्य स्वीकरणं कर्तुम् एकं पात्रम् आवश्यकं किल, तद् पात्रमस्ति संस्कृतम्। अन्यमपि एकं लघु उदाहरणं वदामि, भवन्तः चिन्तयन्तु। रैस् अस्ति अस्माकं, रैस् वयं खादितुं शक्नुमः, किन्तु रैस् उपरि एकं कवर् भवति। तत् कवर् किमर्थम् इति वयं चिन्तयामः, किन्तु कवर् नास्ति चेत् अनन्तर जनरेशन् कर्तुं न शक्नुमः। संस्कृतमपि तदेव। अद्य यदस्ति वयं सर्वे खादितुं शक्नुमः। रामायणमस्ति, महाभारतमस्ति, इंग्लिश् भाषायां पठामि, मातृभाषायां पठामि, पठतु। किन्तु परम्परया एतत् स्थापनीयं चेत् दशसहस्र अथवा ततोप्यधिकवर्षाणि वेदपरम्परा एवमेव स्थापिता। कया? संस्कृतभाषया। संस्कृतस्य तादृश एक सिस्टम्, तादृशं न कुर्वन्ति चेत्, पद्धतिः नास्ति चेत् संस्कृतं न तिष्ठति स्म। तस्मात् अस्माभिः सर्वैः किं करणीयम् इत्युक्ते, मम जीवने अहं संस्कृताय किमपि करोमि इति निश्चयः स्वीकरणीयः। संस्कृतभारत्याः एक कार्यपद्धतिः अस्ति। वयं कुत्रापि उपदेशं न कुर्मः, भवान् वदतु, भवान् करोतु इति वयं न वदामः। कः संस्कृतेन सम्भाषणं करोति? अहं करोमि प्रथमम्, अनन्तरं वयं कुर्मः। एकोऽहं बहुस्याम्। 30 वर्षपूर्वं, 30 वर्षपूर्वं संस्कृत
संस्कृतं वदन्ति स्म तदपि अत्यन्तं कठिनं संस्कृतं कोऽपि अवगन्तुं न शक्नोति किन्तु संस्कृतभारत्याः केचन युवकानां समर्पणकारणेन अश्रान्तपरिश्रमकारणेन प्रपञ्चस्य कोणे कोणे अद्य संस्कृतस्य गर्जनं वयं श्रोतुं शक्नुमः अमेरिकायां भवतु दुबै मध्ये भवतु न्यूजीलैण्ड् मध्ये भवतु आफ्रिका मध्ये भवतु सर्वत्र वयं संस्कृतभारत्याः कार्यकर्तारः संस्कृतेन एव सम्भाषणं कुर्मः वयं जीवामः अस्माकं जीवने किमपि कष्टं नास्ति जनाः वदन्ति संस्कृतेन जीवनं कर्तुं न शक्यते इति जीवनं कर्तुं शक्यते प्रथमं मनः आवश्यकम् अनन्तरम् एकः तपः करणीयः भारतस्य हृदयः तपः कर्तुमेव भगवता निर्मितम् तपः इति सरलं कार्यं न समग्र प्रपञ्चे भवन्तः पश्यन्तु यस्य कस्यापि धर्मस्य उद्भवः भवन्तः पश्यन्तु अत्र मुस्लिं धर्मः अस्ति तस्य कृते ये नबीतः आरभ्य कति जनाः तदर्थं तपः आचरितः तेषां जीवनम् अत्यन्तं कष्टकरमासीत् अद्य ते सुखेन जीवन्ति यस्य कस्यापि धर्मस्य विषये यत्किमपि उत्तमकार्यस्य विषये भवन्तः चिन्तयन्तु जनाः तादृश कष्टम् अनुभूय तपः तस्य आचरणं कृत्वा स्वदेहः सम्पूर्णम् अग्नौ स्थापयित्वा अन्येषां सर्वेषां कृते मधुवितरणं कृतवन्तः ते तादृशाः अस्माकं ऋषयः तादृशानां परम्परायां वयं जन्म प्राप्तवन्तः एकैकस्य भारतस्य अन्तरङ्गे अपि तादृश अग्निः अस्ति एकैक भारतीयस्य अन्तरङ्गे अपि तादृश जीवनस्पन्दनमस्ति तस्य स्पन्दनस्य तस्याः अग्निस्फुलिङ्गस्य विश्वे सर्वत्र तस्य कारणेन प्रकाशः दातव्यः पुनः एकवारम् अस्माकं भारतीय धर्मः अस्माकं भारतमाता अस्माकं राष्ट्रं लोकस्य गुरुस्थाने उपविश्य समग्र प्रपञ्चस्य कृते समग्र विश्वस्य कृते ज्ञानस्य प्रकाशः ददातु तदर्थम् अस्माकं सर्वेषां जीवनं तस्याः मातुः पादकमलयोः वयं समर्पयामः तावदेव उक्त्वा जयतु संस्कृतं जयतु मनुकुलम् इति मनसि विचार्य अहं समापयामि जयतु मनुकुलम् धन्यवादः पद्मकुमार जी इदानीं प्रश्नोत्तरवेला भविष्यति संस्कृतविषये संशयाः सन्ति चेत् पद्मकुमार महाशयस्य समीपे प्रष्टुम् एकः अवसरः अस्ति संशयः नास्ति